लीलारब्ध स्थापित लुप्ता किल लोकातीर्थै योगिभिरन्तर् हृदमेज्ञां बालादित्य श्रेणी समान द्युतिपुञ्जां गौरीम् अम्बामम्बुरुहर्षिम् आमीडे आशापाशकलेश विनाशं विदधानां पादाम्बोज ध्यानपराणां पुरुषाणाम् ईशिमीशाङ्गार्धहरां तां तनुमद्यां गौरीम् अम्बाम् अम्बुरुहर्षिम् आमीडे प्रत्याहार ध्यान समाधि स्थितिभाजां नित्यं चित्ते निर्वृत्तिकाष्ठां कलयन्ति सत्यज्ञानानन्दमयीं तां तडयाभां गौरीम् अम्बामम्बुरुहर्षिम् आमीडे चन्द्रापीडानन्दितमन्द स्मितवक्त्रां चन्द्रापीडालङ्कृतलोला लकभाराम् इन्द्रोपेन्द्रार्चितपादां भुजयुग्मां गौरीम् अम्बामम्बुरुहर्षिम् आमीडे नानाकारै शक्तिकदम्बै भुवनानि व्याप्तस्वैरं क्रीडति यासो स्वयमेका कल्याणीं तां कल्पलतामानतिभाजां गौरीम् अम्बामम्बुरुहर्षिम् आमीडे मूलाधारातुत्थितवन्तीं विधिरन्ध्रं सौरं चान्द्रं धाम विहाय ज्वलिताम्बीं शूलां सूक्ष्मां सूक्ष्मतरां ताम् अभिवन्द्यां गौरीम् अम्बामम्बुरुहर्षिम् आमीडे आदिशान्तामक्षरमूर्त्या विलसन्तीं भूते भूते भूतकदम्बं प्रसवित्रम् शब्दब्रह्मानन्दमयीं ताम् अभिरामां गौरीम् अम्बामम्बुरुहर्षिम् आमीडे यस्या कुक्षौ लीनमखण्डं जगदण्डं भूयो भूयः प्रादुरभूत् अक्षतमेव भर्ता सार्धं तं स्फटिकाद्रौ विहरन्तीं गौरीम् अम्बुरुहर्षिम् आमीडे यस्यामेतत् प्रोतमशेषं मणिमाला सूत्रे यद्वत् क्वापि चरं चाप्यचरं च तामाध्यात्मज्ञानपदव्या गमनीयां गौरीम् अम्बामम्बुरुहर्षिम् आमीडे नित्यसत्यो निष्कल एको जगदीश साक्षी यस्या सर्गविधौ संहरणे च विश्वत्राणं क्रीडनशीलां शिवपत्नी गौरीम् अम्बुरुहर्षिम् आमीडे पूजाकाले भावविशुद्धिं विदधानो भक्त्या नित्यं जल्पति गौरी दशकं य वाचां सिद्धिं सम्पत्ति उच्चै शिवभक्तिं तस्यावश्यं पर्वतपुत्री विदधाति गौरी अम्बामम्बुरुहर्षिम् आमीडे।